श्रीमते रामानुजाय नमः। विविध विचित्रात्मक जगतः सृष्टि एवं स्थितिः कथं प्रचलन् अस्ति, केन कारणेन तस्य धारणपोषणादिकम् एवं लयादिकं सम्पत्स्यते इत्यस्मिन् विषये विचारपराः बहवः सन्ति। विज्ञानिनः, संज्ञानिनः, प्रज्ञानिनः सामान्य तार्किक विषये सन्निरताः इति बहवः जनाः बहुषु प्रकारेषु अस्मिन् विषये निमग्नाः धुरन्तराश्च सन्ति। सर्वेषां सर्वसमयतोऽयं विषयः एवं सर्वसम्मतोऽयं विषयः कश्चन शक्तिविशेषः सर्वं प्रचालयति इति। या शक्तिः सृष्टिशक्तिरासीत्, यस्याः शक्त्याः शक्तिरूपस्य वा संकल्पमात्रेण सृष्टिः सञ्जाता, तस्या एव शक्त्या कारणेन सर्वेषां चराचरात्मकप्रपञ्चस्य विविधजीवराशीनाम् एवं अचेतनानां पदार्थानां शक्तिरूपाणामपि सत्तास्थितिप्रवृत्त्यात्मकक्रियादयः सञ्जायन्ते इति तेषां मतम्। यः कारणपुरुषः स एव अन्तर्यामी, यः अन्तर्यामी स एव नियन्ता, यः नियन्ता अस्ति तस्मिन्नेव महापुरुषे परमपुरुषे सर्वकारणभूते सर्वे प्रलीनाः अत्रत्या भवेयुः इति तत्र ऐक्यत्वं संस्थापितं सर्वैः। यः कारणपुरुषः स एव कर्ता कारयिता च, यः कर्ता कारयिता स एव स्वीकर्ता सर्वेषां प्रपञ्चस्य चेतनाचेतनात्मकरूपाणां, स एव पुनः सृजति, स एव पुनः पुनः सृजति इति वेदान्तीनां पक्षः। विज्ञानिनां शक्तिरपि, विज्ञानिनां सिद्धान्तोपि कश्चन शक्तिविशेषः, तत्तु कान्तशक्तिर्भवेत्, विद्युच्छक्तिर्भवेत्, विद्युत्कान्तशक्तिर्भवेत्, आकस्मिकी शक्तिर्भवेत्, यादृच्छिकी शक्तिः भवेत्, अनामधेया शक्तिर्भवेत्। काचन शक्तिः, कश्चन शक्तिसमूहः सर्वसामूहिक प्रापञ्चिकशक्ति कास्मिक एनर्जी इति आङ्ग्लभाषायाम् अभिधीयते। यद् सर्वप्रापञ्चिकात्मक सामूहिकी शक्ति, प्रात्येकिकी शक्ति इति सर्वेषां मतं विद्यते। अतएव सर्वशक्तिषु विद्यमानेषु शक्तिसमूहस्य मकुटरूपे अथवा मूर्धन्यरूपे कीदृशी शक्ति विद्यते इति अस्माकं पूर्वाचार्याः परमर्षयः पर्यपृच्छन्। तेषाम् अगाध तपस्वाध्याय ब्रह्मचर्य निष्ठा प्रसूता अयमेव विषयः। श्रुतिशक्ति सर्वस्मात् परतरा विद्यते इति बहुषु शक्तिगणेषु परास्य शक्तिर्विविधैव श्रूयते स्वाभाविकी ज्ञानबलक्रिया च इत्युपनिषदि। अतएव तेषां सिद्धान्तः प्रसूतः अयं विषयः। श्रुतिशक्तिः सर्वेभ्यः शक्तिगणेभ्यः विशिष्यते इति। कीदृशी श्रुतिशक्तिः? श्रूयते इति श्रुतिः। केन श्रूयते? छात्रेभ्यः श्रूयते, माणवकेभ्यः श्रूयते, श्रोतृभ्यः श्रूयते इति श्रुतिर्वा? न न न। तपःपूतैः तेषां परमपवित्रोत्तम तपस्सञ्चात साक्षात्कार समये श्रूयते इति श्रुतिः। न तु अस्माकं मुखोच्चारण समये कर्णद्वारा श्रूयते इति श्रुतिः इति सामान्यार्थः। आम्नायते इति आम्नायः, श्रूयते इति श्रुतिः, छादयति इति छन्दस्, वेदयति इति वेदः इति चत्वारः अर्थाः तत्र संसिद्ध्यन्ते। तत्र श्रूयते इति श्रुतिः इत्यर्थः कीदृशः? तपःपूतानां परम पवित्रतम अनुष्ठानेषु सन्निरतानां काष्ठावस्थायां परिपक्वावस्थायां भगवता द्योतितानाम् अर्थानां तेजसा भगवतः सत्यसंकल्पस्य दिव्य मुखारविन्दात् श्रूयते इति श्रुतिः। आम्नायते इति आम्नायः। केन आम्नायते? आचार्येण आम्नायते वा? न तु अध्यापकाः सुखपक्षिवत् किमपि स्वीकृत्य पुनः पुनः उच्चार्यमानाः सन्ति। तादृशाः शब्दाः लौकिका एव।
आम्नायते इति केन आम्नायते महाभूतस्य सर्वेषां भूतानाम् आदिकारणभूतस्य परमपुरुषस्य उच्छ्वास निश्वास रूपेण तेनैव सृष्ट्यवसरे चतुर्मुखं प्रति आम्नायते इति आम्नायः इत्यर्थः। सृष्ट्याद्यवसरे चतुर्मुखेन आम्नायते इति आम्नायः तस्मिन्नेव समये वैवस्वत स्वायंभुव अत्रि विष्णुहारीत वृद्धहारीत अम्बरीष याज्ञवल्क्य उशन अंगिर यम आपस्तंभ कात्यायन लाट्यायन श्राव्यायन शकटायन बोधायन संवर्त शातातप वशिष्ठ पिशिष्ट कण्व भृगु अस्ति पुलस्त्य अगस्त्य तक्ष गौतमादीनां महर्षीणां तपस्सिद्धि समये साक्षात्कारावसरे आम्नायन्ते श्रूयन्ते इति आम्नायः श्रुति इत्यर्थः अत्र अस्माभिः निर्धारणीयः न तु सामान्यार्थः। परमविशिष्टतम अक्षर शब्दयुक्तेषु असंख्यात मणिगण इव संस्थूयमान अतिविशेष शक्तिनिकरेषु श्रुत्यालयः संस्थापितः। सामान्य व्युत्पत्तीनां सामान्यार्थानां प्रकटन प्रसवमात्रेण तस्य वैशिष्ट्यं श्रेष्ठत्वं तत्र नश्यति इति आचार्यवर्याणां मतम्। श्रुतिशब्दस्य श्वेतर समस्त शब्द वैशिष्ट्यं विद्यते। किं तस्य गुणस्य नाम श्वेतर समस्त शब्द वैलक्षण्यम् अथवा वैशिष्ट्यमिति। यथा परमपुरुषः सत्यसंकल्पः श्वेतर समस्त वस्तु विलक्षणस्वरूपः स्वजातीय स्वजातीय विजातीय स्वगताति सर्वभेद वस्तूनां कृते सः तु विलक्षण इति विशिष्टाद्वैतीनां मतम्। तदपि अस्माकं मुखात् अपि शब्दाः सञ्जायन्ते। आगच्छ उपविश पिब तिष्ठ इत्यादिकं शब्दजातमेव विद्यते किल। परन्तु श्रुतिशब्दानां कृते श्वेतर समस्त शब्द अक्षर विद्या वैलक्षण्यं येन न संस्थाप्यते तस्य वैदिक विद्या अध्यापन अध्ययनादि व्यवसायः आयासापरं कर्म विद्यान्या शिल्प नैपुण्यम् इति वद् गर्हितं भवेत्। दूरीकार्यः तादृशः सिद्धान्तः तादृशः व्यवसायः। वेदशब्दस्य वेदयतीति वेदः किं वेदयति? भ्रातरं मातरं पितरं वेदयति वा? कुक्षि विद्यां वेदयति वा? कुक्षिपूर्णं कथं कार्यं, मस्तिष्कपूर्णं कथं कार्यं, पुस्तकसेवनं कथं कार्यं, परीक्षा केन प्रकारेण लेखनं कार्यं, अंकः कथं सम्पादनीयः, धनं कीदृशं विधानेन अनेन सम्पादनीयः इत्यादि विषयाणां वेदनं वेदस्य वा? वेदयतीति वेदः किं वेदयतीति वेदः? प्रत्यक्षे विद्यमानानां वस्तूनाम् अपरोक्ष विषयस्य वेदनं वेदस्य। यन्न दृश्यते तस्य वेदनं, यदृश्यते तत्र अदृष्ट विभागस्य प्रदर्शनं, यद् न दृश्यते कदाचन केनापि तस्य विषयस्य विदर्शनं, विविधानां दर्शनानां कृते यद् अपरोक्षम् अन्तर्दर्शनम्, अन्तर्दृष्टानां पदार्थानां परदर्शनम् इति सर्वस्मात् विशिष्टतमं सन्दर्शनं येन स्वाप्यते अस्माभिः तदेव वेदस्य वेदत्वं। पञ्चधा मया अधुना कथिता तत्तु वयं स्थापयामः। प्रत्यक्ष पदार्थानां दर्शनम् अस्माभिः क्रियते। किं दृश्यते अस्माभिः? वातः पवते, अग्निः ज्वलति इत्यादिकं तु ज्ञायते एव सर्वैः, अक्षिसम्पन्नैः सर्वैः ज्ञायते एव। परन्तु वायुः कश्चन शक्तिविशेषः, अभिमानी व्यपदेशस्तु विशेषानुगतिभ्याम् इत्युक्तं व्यासार्यैः ब्रह्मसूत्रे। यद्यत् अस्माभिः अक्षिगोचरं विद्यते सर्वेषां तादृशानां पदार्थानां कश्चन शक्तिविशेषः देवतारूपेण नियमनं कुर्वन् अस्ति इति। अतएव किल वायुरस्ति, वायुः पवते, कया शक्त्या पवते? कश्चन वायु इति नामवान् अधिकारिपुरुषः, देवता अतिदेवता अधिकारिपुरुषः विद्यते। द्वादशमासाः संवत्सरः इति वेदे विद्यते, सर्वे ज्ञायते एव। आङ्ग्लभाषायां पुस्तकं पठित्वा ज्ञातुं शक्यते किमर्थं वेदः अपेक्षते, आचार्यः अपेक्षते। द्वादशमासाः संवत्सरः इति सर्वैः प्रपंच मूले मूले कोणे कोणे स्थितवानानां कृते द्वादशमासाः संवत्सरः इति अभिज्ञायते एव, संज्ञात समवगतोऽयं विषयः। किमर्थम् उपविश्य उपवीदादिकं सन्धारयन्, किमर्थं पुण्ड्रादिकमपि सन्धारयन् अनुष्ठानादि संयुक्त रूपेण अनेन क्रमेण द्वादशमासाः संवत्सरः इति किमर्थम् उच्चारणं कार्यं? सर्वैः समवगतमेव। परन्तु शास्त्रवर्याः एवं तपःपूताः एवं सिद्धान्तपारङ्गताः एवं संस्थापयमानाः सन्ति।
द्वादश मासा संवत्सर इति सर्वै ज्ञायते एव, परन्तु द्वादश मासानाम् अतिदेवता विषयिक ज्ञानं, संवत्सरस्य अतिदेवता ज्ञानम् एवं उच्चार्यमान मंत्रशक्त्या मास संवत्सर देवतानां वशीकरण शक्तिः, अनया शक्त्या सर्वकार्य संसिद्धिः न तु आङ्ग्लपुस्तकात् सञ्जायते सम्प्राप्यते इत्यनेन कारणेन द्वादश मासा संवत्सरः इति विशिष्यते। अतएव प्रत्यक्षे यद्यद् अस्माभिः दृश्यते सर्वेषां प्रत्यक्ष दृष्टसम्पन्नानां कृते अपि अदृष्टविभागो अस्ति। अतएव शास्त्रवर्याणां मतम् अविज्ञातसहस्रज्ञायमिति। यत्किंचित् अस्माभिः दृश्यते तत्तु एकभागे एव, अविज्ञातसहस्रं तत्र विद्यते। विज्ञात प्रत्यस्मिन् एकविषये अविज्ञातसहस्रं विद्यते इति। यद्यत् श्रूयते तत्तु एकभागे एव, लवलेश एव। गोपुच्छ श्मश्मग्रज्ञाय रोमाग्रज्ञायेन अस्माभिः भाव्योऽयं विषयः। गो अथवा गजः कीदृशं मृगः? बृहदागरः किल? बृहदागरस्य गजमृगस्य पुच्छो अस्ति। पुच्छे लोमगणाः सन्ति। लोमगणेषु कच्छन लोमविशेषः, तस्मिन् लोमे अग्रभागः विद्यते। अयमेव भागः अस्माकं विज्ञान प्रज्ञान ज्ञान सञ्जातः ज्ञानभागः। परिपूर्णतया ज्ञानम् अवगन्तुं श्रुति वेदशब्दस्य एव तत्र व्युत्पत्तिः प्रसिद्ध्यते। वेदयति इति वेदः यद् तव प्रत्यक्षज्ञानेन, अनुमानज्ञानेन, सामूहिकज्ञानेन, अनुभवज्ञानेन, अनुभूतिज्ञानेन, वैज्ञानिकज्ञानेन, साधनज्ञानेन, कृत्रिमज्ञानेन, प्रौद्योगिकज्ञानेन, योगज्ञानेन यद्यत् सम्प्राप्तमस्ति तत्सर्वम् अपूर्णमेव। यद्यद् एतेषां ज्ञानानां कृते असाध्यतया दूरीकृताः, तस्य ज्ञानस्य प्राबल्यं पूर्णतया स्वीकर्तुं शक्यते एकेन ज्ञानेनैव। तज्ज्ञानं वेदज्ञानम् इति कथितम्। अतएव वेदवर्याः वेदान्तपारङ्गताः विद्वत् अपश्चिमाः एवं वदन्तः सन्ति। प्रत्यक्षविषये दृष्टविषयाणाम् अदृष्टभागः, अदृष्टविषयाणां दृष्टभागः, दृष्टविषयाणां दृष्टभागस्यापि समीचीनतया अर्थम्। अदृष्टविषयाणाम् अदृष्टभागाः एवं परादर्शनं परदर्शनं परोक्षम् अपरोक्षम् इति सर्वस्मात् परतरं जिज्ञानं विद्यते। यतो वाचा निवर्तन्ते अप्राप्य मनसा सह इति श्रुतिषु। अतएव दृष्ट दृष्ट, दृष्ट अदृष्ट, अदृष्ट दृष्ट, अदृष्ट अदृष्ट एवं परोक्ष अपरोक्ष इति सर्वेषां ज्ञानानां सामूहिक प्रसादः श्रुति प्रसादः, श्रुति महिमा इति। वेदयति इति वेदः इति चेत् तव रोमाग्र विषय ज्ञानं प्रारभ्य परमपुरुषस्य पदारविन्द ज्ञान पर्यन्तं सर्वं प्रापयति इति वेदयति इति वेदः। अत्र विद् धातुः न तु ज्ञान विशेष एव, प्रापण विषये अपि विद् प्राप्ति इत्यपि तत्र धात्वर्थः संसिद्ध्यति। सामान्य विज्ञानं वेदयति, परन्तु वेद विज्ञानं प्रापयति इति तत्र विशेषः। लौकिक अलौकिक विद्ययोः विद्यासमूहेषु कश्चन भेदः दृश्यते एव। लौकिक विद्या बोधयति, परन्तु वैदिक विद्या भावयति, प्रापयति, साधयति इति तत्र अर्थविशेषः। अतएव अन्नम् इत्युच्चार्यते चेत् लौकिकविषये अन्नम् इति अवगम्यते, तत्तु येन केनापि प्रकारेण साधनीयः। परन्तु अन्नमिति अकारबीजः, नकारबीजः, नकारबिन्दुः इति मन्त्रबीजकीलक अस्त्रशस्त्र प्रयोग अङ्गन्यास करन्यास मुद्रा आवाहन उपस्थान विसर्जनात्मक प्रकाररूपेण प्रयुज्यते चेत्, प्रयुङ्क्ते चेत् कश्चन अन्नं तु हस्तामलगतं भवति, झटिति प्राप्नोति। अतएव वेदशक्तिः, प्रापणशक्तिः, लौकिकपठनशक्तिः, ज्ञापनशक्तिः, ज्ञाप्यते ज्ञाप्यते इदमस्ति, अत्र अस्ति, एवमस्ति इति ज्ञाप्यते एव, न तु प्राप्यते किल। अतएव वैदिकशक्तिः प्रथमतया वैदिकपुरुषाः वैदिकविषया भावेन, वैदिकतत्त्वाभावेन वेदं कथं एते पाठयन्तः स्युः, कथं एते पठितारः स्युः। अतएव मया एवम् उद्बोध्यते अत्र प्रथमतया वेदस्तु त्यजनीय एव। वेदविषयस्य, वेदशब्दस्य व्युत्पत्तिः श्रूयते इति श्रुतिः, छादेते इति छन्दः, छादेते इति छन्दः कीदृशोऽयं विषयः? दुष्टान् कृते पत्नी अस्ति, कुलस्त्री अस्ति, परपुरुषाणां दर्शनमात्रेण प्रकाशितभागानाम् आचरणं कुर्वति स्म। सुस्त्री, कुलस्त्री, सुव्रता, पतिव्रता, सुचरित्रा इति ख्याता श्रीः परपुरुषाणां दर्शनमात्रेण
व्यक्तभागानामपि आच्छादनं कुर्यात्, परन्तु स्वपुरुषस्य स्वभर्तृविषये आच्छादितभागानामपि प्रकाशनं कुर्यात्। अत एव उत त्वपश्यन्न ददर्श वाचं उत त्वश्रृण् वन्न शृणोत्येनाम् उत त्वस्मै तन्मं विसस्रेजाये भवत्य उशती सुवासाः इति श्रुतिः। अत्र वेदविषये शक्तित्रयं विद्यते, शब्दशक्तिः, अर्थशक्तिः, प्रयोगशक्तिः इति। वेदानां विषये गौरवबुद्धिः, वेदानां विषये पूज्यताबुद्धिः, वेदानां विषये अभिरुचिः अथवा जिज्ञासा, वेदानां पठनं पाठनम् इति सर्वं श्रुतियोगः। किमुच्यते? श्रुतियोगः इत्युच्यते। भवतु नाम। अनन्तरं श्रुत्युक्तदेवताविषये परमप्रीतिः भक्तिः। श्रुतिमार्गदर्शकस्य गुरुविषये परमा प्रीतिः, अत्युत्तमस्नेहः, भव्यबुद्धिः, तद्विद्धि प्रणिपादेन परिप्रश्नेन सेवया इति गीताचार्यस्य वचनवत् यस्य देवे परा भक्तिः यथा तेवे तथा गुरौ इति श्वेताश्वत्रोपनिषदि यदुक्तं तेनैव प्रकारेण न तु वेदविषये शब्दपरिचयः, भामपरिचयः, पठनपाठनादिकम् एवं वेदविषयाणां गौरव, पूज्यता, आकर्षण इत्यादिकं येन प्राप्तमस्ति स तु वेदयोगयुक्तः। परन्तु वेदोक्तदेवताविषये प्रीतियुक्तः, वेद मार्गदर्शकस्य गुरुविषये अत्यंत प्रीति शरणागति भक्ति संपन्नः, वेदोक्त सर्वेषु यज्ञक्रमेषु एवं नित्यानुष्ठान नैमित्तिक काम्यादि विषयेषु निरतः निष्काम्यानुष्ठानपरः सः वेद अभियोगः। स तु वेद अभियोगः। वेद योगः सर्वत्र विलसति एव, वेद अभियोगः वैरल्येन बाधितः। विरलाः मृग्यमान दशांगताः तादृशाः विद्यन्ते महीतले। अनन्तरं तु वेद विनियोगः, वेद शक्ति द्वारा किमपि तत्र विनियोगरूपेण कर्तुं शक्यते वा? सा तु श्रीसूक्तस्य अधिकारी विद्यते। अभूतिमसमृद्धिं सर्वान् निर्नुत मे गृहात् इति वदति। अभूति एवं असमृद्धिं च निर्यात्, मम गृहात् निर्यास्यामि, प्रेषयिष्यामि। कं प्रेषयिष्यामि? कां प्रेषयिष्यामि? अभूतिं प्रेषयिष्यामि, असमृद्धिं प्रेषयिष्यामि इति मन्त्रबलमस्ति। परन्तु सा तु दरिद्रोऽस्ति, स्वविषयोपि न कर्तुं शक्नुयात्, अन्येषां विषये अपि दरिद्रमोचनं न कर्तुं शक्यते तेन। वेद विनियोगः न तु सर्वत्र सम्पत्स्यते, किञ्चित् तस्यापि विश्वासलोपः अस्ति। सा कथं स्वार्थं वा परार्थं वा कथं कुर्यात्? अस्मिन्नेव प्रपत्रे एते पठितवन्तः धनरूपसहायः महते प्रमोदाय एवं तेषां शक्तिकराय तेषां सम्पन्नत्वं प्राप्यते चेत् ते महान् उत्साहसम्पन्नः विद्यालयस्य अस्य निर्वाहकः धनसहायेन सर्वं कर्तुं शक्यते। धनमूलम् इदं जगत् इति श्रेष्ठानामपि वचनं विद्यते। धनं विना किमपि न कर्तुं शक्यते भगवतापि इति बहूनां मतम् अनुभूतमेव। परन्तु अयमेव विषयः अस्माभिः पाठ्यः, बोद्धव्यः, ज्ञेयश्च। सर्वस्मात् परतरा शक्तिः भगवतः संकल्पशक्तिः। यः अनुग्रहस्य पात्रभूतः तस्य संकल्पः कार्यं कुर्यात्। या तु क्षुण्णः क्षुद्रः तस्य विषये भगवतः दयाशक्तिं कार्यं कुर्यात्। यः योग्यः भगवान् अनुग्रहरूपेण उद्धरति। या अयोग्यः पापिरस्ति, अमर्यादः, क्षुद्रपुरुषोऽस्ति, अभद्रः, तस्मिन् विषये दयां भगवतः दयायुधस्य प्रयोगः कुर्यात्। अतएव भगवतः उभयशक्तिविशिष्टः इति भगवतो नाम किल। दयाशक्ति अनुग्रहशक्ति अथवा अनुग्रहशक्ति अनुकंपाशक्ति इति। अर्हाणां पूज्यानां श्रेष्ठानां कृते अर्हाणां कृते अनुग्रहशक्ति, अनर्हाणां नीचानां दुष्टोत्तमानां अपराधचक्रवर्तीनां कृते दयाशक्ति इति। अतएव प्रथमा शक्तिः अनुग्रहशक्ति, द्वितीया शक्ति दयाशक्ति। भगवतः शंखचक्र गदा पद्म असै शुशूलपाश अंकुश अब्ज बिभ्राण वज्रखेट हलमुसर गता कुन्तमद्युक्रदंश षोडशायुध सुदर्शनस्य श्लोके षोडशायुधस्य साक्षात् सुदर्शनमूर्त्या स्तवनम् एवं क्रियते। भगवान् षोडश आयुधयुक्तः इति। सर्वस्मात् विशिष्टतम आयुधः दयायुधः। अन्येषाम् आयुधस्यापि पराभवो भवेत्,
परन्तु अपराजितः दयायुगः भगवतः। अतएव प्रथमा शक्ति संकल्पशक्ति, द्वितीया शक्ति दयाशक्ति, तृतीया शक्ति मेधाशक्ति। न तो ज्ञानसदृशं पवित्रं विद्यते इति गीताचार्यस्य वचनं विद्यते किल, मेधाशक्तिः। चतुर्था विद्यते अस्माकं उद्योगप्रार्थनाशक्तिः, परिश्रमः एवं प्रार्थना इति उभयोः मेलनं महते शक्तिकराय जयप्रदाय इति शास्त्रेषु विद्यते एव। पंचमोऽयम् उपायः अर्थशक्ति, धनशक्ति, पुरुषशक्ति, कार्यशक्ति, साधनशक्तिरिति। यत्र धनशक्तिरपेक्षते एव, न तु वयं निराकुर्मः, परन्तु यत्र चतुष्शक्त्यात्मक दिव्यस्वरूपं दूरीकृतं विस्मृतं तत्र वेदशक्तिः कदाचित् न भवेत्। संकल्पशक्तिः, दयाशक्तिः, मेधाशक्तिः। कश्चन पंडितः समागतश्चेत् मेधाशक्तिर् अभ्यर्थनीया, अनन्तरम् अर्थशक्तिः अपेक्षते एव। मेधाविनां कृते मेधाशक्तिः, भक्तानां दया एवं अनुग्रहशक्तिः अपेक्षा। सर्वस्मात् कनिष्ठः एव अर्थपुरुषः कुबेरः। अतएव यथा अथवा यदा वेदपाठशाला एवं वेदविद्या अधिकारिणां कृते संकल्प, दया, मेधा, उद्योतात्मक चतुष्शक्तिरूप जागरणं संजायते, तदानीम् अर्थशक्तिः श्वानवत् तत् पृष्ठे संचलति, संचर्यमानं भवति इति शास्त्रविद्वत् वरिष्ठानामपि सिद्धान्तः। दत्तात्रेय विग्रहस्य पार्श्वे वयं तु चतुष्वानरूपेण चतुर्वेदानां दर्शनं वयं कुर्मः बिम्बेषु, शिलासु एवं चित्रेषु। तद्वत् यत्र मेधा, उद्योग, संकल्प, दयाशक्ति अधीना भवेत्, तत्र स्वाधीना भवेत्, स्वतः सिद्धा भवेत् अर्थशक्तिः इति वयं तत्र निरूपितकामाः, स्थापितुकामाः। अतएव अस्मिन्नेव शुभदिने अस्य विद्यालयस्य सामूहिक सर्वलक्षण, अतएव अस्माभिः कथ्यते सर्वलक्षण उद्धार इति, सामूहिक उद्धार इति। आङ्ग्लभाषायां काम्प्रहेन्सिव् कलेक्टिव् इति पदेन तद् व्यवह्रियते। सामूहिक सर्वलक्षण संयुक्त विकासाय भगवान् वेदमूर्तिः अनुगृह्णातु इति तमपि अभ्यर्थये। तदनन्तरम् अत्र वेदविद्या अधुना तु क्षीणा विद्यते, क्षीयमाना विद्यते इति सर्वेषां सर्वसम्मतोऽयं विषयः, सर्वत्र दरीदृश्यते एव। परन्तु किं तस्य कार्यं? मया कथितं कस्मिन् सम्मेलने प्रथमदशायां सर्वे तत्र विद्यमानाः पण्डिताः श्रेष्ठाः विद्या उपासकाः आसन्। धूमविद्या, दहरविद्या, पञ्चाग्निविद्या, वैश्वानरविद्या इति उपासकाः शक्तिसम्पन्नाः आसन्। तदानीं ते तु तेजोविशिष्टाः, नैनं चिन्तन्ति शस्त्राणि, नैनं दहति पावकः इतिवत् संरक्षिताः आसन् ते। तदनन्तरं तस्मात् विद्यास्थानात् अधस्तात् आगत्य सर्वे शास्त्रविषये निरताः, शास्त्रकोलाहलखेली विषये सन्निरताः अभवन्। शास्त्रविषये तर्कादिकं का आगतः, केन रूपेण आगतः इति अविचारितरमणीयानां विषयाणां विचारपराः तत्र सञ्जायन्ते। तादृशाः द्वितीयावसरे, द्वितीयां दशायां तत्र शास्त्रकोलाहलत्वं, शास्त्रलोलत्वं सञ्जातं। यत् भगवल्लोलत्वम् अथवा परमपुरुषब्रह्मलोलत्वं तद् निर्गत्य तदनन्तरं शास्त्रलोलत्वम्, आधार आधेय विषयाणां तर्कविचार निष्कारण अप्रतिष्ठतर्काणां विषये ते प्रविष्टाः। तत्र प्रविष्टाः न पुनरावर्तन्ते, न पुनरावर्तते अनावृत्ति शब्दात् इति ब्रह्मसूत्रे। तद्वत् केवलतर्के प्रतिष्ठानामपि तादृशी एव गतिः, तेपि न पुनरावर्तन्ते। मोक्षे सङ्गताः पुनरागमिष्यन्ति। एवं शुष्कतर्के ये प्रविष्टाः तादृशानामपि परावर्तनं न सम्भविष्यति इति। परब्रह्म विद्या विषये प्रलीनाः प्रोत्सुकाः, अनन्तरं केवल विचार विद्याविशारदाः विचार विवाद संवाद विषये निरताः समभवन्। तदनन्तरं ततोपि अधस्तात् आगत्य ललितकला विषये विमोहिताः। नृत्य, नाटक, संगीत, शिल्प, सामान्य शास्त्र विषये ते सर्वे विलीनाः। अधुना भाषामात्र गौरवेण ते जीवन्ति।
भाषामात्रगौरवेण तदपि कलाज्ञानमपि निर्गतमेव अधुना भाषामात्रगौरवं किं भाषामात्रगौरवम् अहं तु पण्डितः अहं तु तपस्वी इति न केनापि वक्तुं शक्यते मम परमर्षयः पूर्वजाः पितरः पितामहः एवम् आसन् इत्येव वक्तुं शक्यते मम पिता भुङ्क्तवान् इति वचनेन मम क्षुद् निवृत्यते वा एवं परम्परागत ज्ञानस्य परिरक्षण परिपोषण प्रचार प्रसारादि विषयेषु इमे सर्वे क्लीबाः समभवन् केवलं परंपरा गौरवमात्र प्रकटीकरण प्रस्थवनमात्र विषये निरताः स्वयं धीराः पंडितं मन्यमानाः अन्धेनैव नीयमाना यथान्धाः इति दुर्दशां सम्प्राप्तवन्तः अत्रत्याः इति महान् खेदकरोऽयं विषयः खेदकरा इयं स्थितिः अतएव विद्या परब्रह्म विद्या शास्त्र नैपुण्यम् अनन्तरं कला प्रवेशः भाषामात्र गौरवस्तवनम् इति अस्माकं सोपाने अधस्तात् स्थितिः इतः आरुह्य भाषामात्र गौरवात् कलाज्ञानं कलाज्ञानात् शास्त्रनैपुण्यं शास्त्रनैपुण्यात् परब्रह्म सिद्धिः उपासना सिद्धिः इति आगच्छति चेत् महते प्रमोदाय केनचन पृष्टं कथं तुरुष्काः प्रविष्टाः तुरुष्क आक्रमणं कथं सञ्जातं शक्तिसम्पन्नानां मतः अस्माकं सर्वसम्मतोऽयं विषयः इति सर्वेषाम् अस्त्राणां समूहः अस्माकं धनुर्वेदे विद्यते सर्वेषां बलिष्ठानां मन्त्राणां शक्तिः अस्माकं श्रुतिषु विद्यते शत्रुहरणस्य सर्वसिद्धिप्रदानां मन्त्राणां तत्र बहुत्र दृश्यते एव अग्ने यत्ते तपस्तेन तं प्रतितपत योऽस्मान् वेष्टि यं वयं दुष्मः अग्ने यत्ते अर्चिस्तेन तं प्रत्यर्चत योऽस्मान् वेष्टि यं वयं दुष्मः इति मन्त्रोच्चारणमात्रेण शत्रूणां नाशः सञ्जायते कथं तुरुष्काः समागताः ईशायी मत अनुयायिनः कदा अनुदिनं कथं तत्र परिवर्तनं सञ्जायते गङ्गातीरगत सिकता गणवत् बहवः शलभीकृताः ईशायी मते कथम् एवं संभविष्यति इति चेत् अस्माकं सम्प्रदाये अधुना केवलं शक्तिः न विद्यते शक्तिः कुत्र विद्यते या शक्तिः आत्मनि आसीत् सा शक्तिः केवलं वचसा पुस्तकरूपेण स्वात्मप्रशंसारूपेण एव जीवति इत्यर्थः आत्मनि मनसि बुद्ध्यां या शक्तिरासीत् सा शक्तिः अधुना कुत्र विद्यते केवलम् अक्षररूपेण शब्दरूपेण भावनारूपेण प्रशंसारूपेण भवति प्रशंसारूपेण अन्नं भवतु तेन किं कार्यं भवेत् भावनारूपेण अन्नं भवतु लेखनरूपेण अन्नम् इति भवतु शब्दरूपेण अन्नम् इति भवतु अन्नं यावन्न भवेत् तावन् क्षुण्णवृत्तिः सञ्जायते यतः अत्रापि भावना प्रशंसा लेखन शब्द इति चत्वारः स्थानविशेषः अस्माकं पारंपरिकी अथवा सांप्रदायिकी शक्त्या परंपरा शक्तिः यदा शक्तिरूपेण जीवरूपेण यदा प्रभवति यदा तत्र प्रवेशः अथवा प्रवाहः सञ्जायते समाजे तावत् अस्माभिः किमपि न साधयितुं शक्यते किमपि न स्थापितुं शक्यते अत्र वेदपठनस्य मूलकारणं किं पठनकारणैव लोपः विद्यते लोपः कुत्र विद्यते पठनकारणैव लोपः विद्यते आसक्त्या न कोऽपि आगतः वेदं पठितुम् अशक्त्या आगतः दरिद्रस्य कारणात् वा लौकिकपठनविषये आसक्तिर्वा कारणं भविष्यति चेत् कथं वेदविद्या शोभते अतएव ये तत्र तेषाम् अर्थ असौकर्यभावात् असौकर्यवातावरणकारणात् आगच्छन्तः सन्ति अन्य सामान्य विद्या विषये अप्रवेशकारणात् वा अरुचिकारणात् वा समागताः ते अस्माभिः वेद रुचि संयुक्तत्व रूपेण परिवर्तनीयाः क्रान्तिः अस्माभिः स्थापनीया तेषां हृदि अस्माकं मार्गदर्शनेन प्रोत्साहनेन ज्ञानप्रदीपस्य प्रज्वल्यमानस्य ज्ञानप्रदीपस्य ज्वालीकरणरूपेण अस्माभिः संस्थापनीया सा शक्तिः सा रुचिः ते येन केनापि कारणेन ते तत्र समागताः भवतु नाम परन्तु अस्माकं शक्त्या संकल्पेन अस्माकं वैराग्येन ते अपि ब्रह्मकीटाज्ञायेन ते अपि शक्तिसम्पन्नाः रुचिसम्पन्नाः वेदपठनविषये आग्रहसम्पन्नाः यदि अस्माभिः कार्याः तेषां पठनेन समग्रप्रपञ्चस्य कल्याणं भवेत् न तु केवलम् अस्याः पाठशालायाः कल्याणविषये अस्याः प्रान्त
कल्याणविषये अस्याः पाठशालायाः नो चेत् अस्य प्रान्तस्य कल्याणविषये तु वयं तु शोचनीयाः, अधुना शोचनीया स्थितिः विद्यते। परन्तु यदा तेषाम् आसक्तिर्गत्वा आसक्तिः निर्गत्य अनन्तरम् आसक्तिः तस्मिन् स्थाने तत्र व्याप्नोति तदानीं महते प्रमोदाय महते आश्चर्यकराय भवति तेषां वेदविद्या इति अस्माकं मतम्। अत एव वेदपाठकाः अध्यापकाः ये ये विद्यन्ते तेषां प्रथमं कर्तव्यं छात्राणां कृते वेदपठनविषये गौरवं, वेदपठनविषये महिमा प्रदर्शनम्, एवं वेदविद्यायाः वैपुल्यं वैशिष्ट्यं प्राधान्यं च यथोक्तप्रकारेण तद् वज्रलेपायितं भवति चेत् तेषां मनसि तद् वेदपठनस्य सर्वशक्तिदायकत्वेन महान् तत्र कार्यकरो भवेत्। अतएव प्रथमः वयम् आशास्महे अस्य वेदविद्यालयस्य समग्रकल्याण अथवा समग्रहितप्रदः परमपुरुषः या तु वेदपुरुषः अपान्तरतमस् इति नाम्ना अभिधीयते श्रुतिषु वेदपुरुषः स एव साक्षात् हयशीर्षः भगवान् हयग्रीवः अनुगृह्णातु। अध्यापकानां कृते एवं तत्र मानवकानां कृते आयोजकानां पोषकानां कार्यकर्तॄणां कृते महान् बुद्धिः शक्तिः यशस्श्रेयः भगवान् एव अनुगृह्णातु। आदर्शरूपेण अस्य विद्यालयस्य उद्धारणम् एवं संस्थापनं दृष्ट्वा इतर पाठशाला न तु वेदविषये मात्र लौकिकपाठशालादिषु अपि पाठ्यक्रमः एवमेव अस्माभिः कार्यः। पाठशाला पाठ्यक्रमः पाठः पठनं पठनसिद्धिः इत्युच्यते चेत् अस्मात् विद्यालयात् एव ग्रहणीयाः इमे सर्वे विषयाः इति आदर्शकत्वं यदि प्राप्यते चेत् महते प्रमोदाय मन्ये भगवान् अनुगृह्णाति अवश्यम्। अस्माकं प्रार्थना एवमेव विद्यते। सर्वेषां सत्प्रार्थनानां सार्थीकरणसमर्थः सर्वलक्षणसम्पन्नः सत्यसङ्कल्पः सत्यकामत्वादिगुणालङ्कृतः अनवधिकातिशय असङ्ख्येयकल्याणगुणगणः महान् पुरुषोत्तमः पुनः पुनरपि वयम् अभ्यर्थयामहे स अनुगृह्णानिति वर्धताम् अभिवर्धताम् इति अस्माकं हार्दानि मङ्गलानि आशास्महे। अधुना विरामः। नमो नमः।